श्रावण मंगळवार दुर्गाष्टमी विशेष दुर्गास्तुती नमस्से पुंडरीकाक्षी देवीं परमदैवतां कालीं त्रिनेत्रां वरदां शांभवीं शंकरीं शिवां भक्तिप्रियां भक्तिरूपां भवानीं भववल्लभां भैरवीं भीमवदनां भीमां भीमननां शुभां वैष्णवीं विष्णुरूपां च विष्णुकार्यकरीं क्रियां संहारकारिणीं सृष्टिकारिणीं स्थितिकारिणीं कपर्दिनी करालाक्षीं चंद्रशोभितमस्तकां श्यामां श्वेतां तथा गौरीं विचित्रां चित्रसुन्दरीं कौमारीं शक्तिधात्रीं च देवानां शक्तिरूपिणीं चतुर्भुजां च द्विभुजां षड्भुजाष्टभुजां तथा देवीं दशभुजां कालीं बहुषोडशसंयुतां अष्टादशभुजां कालस्वरूपां लक्षनेत्रिणीं सहस्रचरणां कोटिचविनिष्फलरूपिणीं स्थूलां शुद्धां च सूक्ष्मां च खर्वाश्चात महत्तमां दीर्घजिह्वाम् अप्रमेयां स्तवनीयां बृहच्चिरां कामरूपां कामगमां मंत्ररूपां जगन्मयीं ब्रह्माण्डकोटिजठरां सर्वमाकाशवासिनीं विन्ध्यान्द्रीनिलयां शैलतनयां लोकपावनीं शिववृक्षस्थितां बिल्वलस्तां गिरीवासिनीं श्रीदुर्गां दुर्गतिहरां शान्तां शान्तजनप्रियां पद्मालयां च पद्माक्षी सहस्रदलवासिनीं त्वं स्वाहा त्वं स्वदा त्वं ह्रीस्त्वं बुद्धिस्त्रिविदप्रसूः त्वां नमस्यामहे देवीं दारिद्रहृदयं शिवं श्रीरूपां परमानन्दरूपां ब्रह्मसनातनीं नमामः प्रणमामस्त्वं सन्नमामः सुवक्तितः।